नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं रत्नावली नाटिकायाः चतुर्दश भागस्य विषये आलोचनां करिष्यामः। तर्हि अयान्तु विषयारम्भं कुर्मः। सहसाग्निः कुत्र प्रज्वालितः अंतःपुरे कस्मिन् ग्रामे अग्निदाहः संजातः। लावणक ग्रामे प्रमाद शब्दस्यार्थः कः मिथ्या प्रचारः। समाश्वसी ही इत्यस्यार्थः कः धैर्यं धर इति। अकारणम इत्यस्यार्थः कः बिना कारणेन। पतंगवृत्तिः का यथा पतंगः इत्युक्त कीटः आगत्य आलोकस्य निकटे स्वयमेव जीवनं नाशयति तथैव राजा उदयनः अग्नौ प्रविश्य आत्मानं नाशयति इति कारणात् वशुभूतिः कथयति किमर्थं वृथा पतंगवृत्तिम् आचरति इति। पतंगवृत्तिं कः कृतवान्? राजा उदयनः। राज्ञाः उत्तर्यं कः गृहीतवान्? विदूषकः वसन्तकः। हुतभुक् शब्दस्यार्थः कः अग्निः। चक्रवालम् इत्यस्यार्थः कः मण्डलम्। वासवदत्तायाः पथोपदेशकः कः भवितुम् उवाच। विदूषकः वसन्तकः। भरतकुलस्यार्थः कः राजकुलः। दुःखवसानम् इत्यस्यार्थः कः दुःखनाशम् अथवा दुःखनाशनम्। आसन्न शब्दस्यार्थः कः समीपम्। स्वस्थावस्थितये इत्यस्यार्थः कः शान्तरूपेण तिष्ठति। अभिलाषः इत्यस्यार्थः कः इच्छा अथवा कामना। अंशुक शब्दस्यार्थः कः शाटिका अथवा स्त्री परिधृत शाटिका वस्त्रम्। प्रत्यूतम् इत्यस्यार्थः कः पतितम् अथवा स्खलितम् अथवा वस्तुतः। अविलंबस्व इत्यस्यार्थः कः आश्रयस्व अथवा धरः। पावकः कः अग्निः। संतापः इत्यस्यार्थः कः कामज्वरः। अवन्त्यात्मजा का वासवदत्ता। निगड़ संयता इत्यस्यार्थः कः शृंखलाबद्धा। स्वप्ने कस्य मतिः अभ्रमत् उदयनस्य प्रेक्षितव्य इत्यस्यार्थः कः द्रष्टव्यः। विक्रमबाहोः अमात्यः कः वशुभूतिः। वासवदत्तायाः हस्ते सागरिकां कः समर्पितवान्? योगन्धरायणाः। सागरात् कां प्राप्तवन्तः? उत्सागरिकाम् अथवा रत्नावलीम्। सागरात् प्राप्त कारणात् कस्याः नाम
सागरिका अथवा रत्नावली अभवत् सागरिकायाः सागरिकायाः नाम किमर्थं सागरिका अभवत् अथवा रत्नावल्याः नाम किमर्थं सागरिका अभवत्। उदयन वासवदत्तयोः मंत्री योगंधरायणः भवति। अयं च योगंधरायणः वणिक्सकाशात् इमां रत्नावलीं प्राप्तवान्। तदनु आगत्य उदयनाय समार्पयत्। सागरात् इयं रत्नावली प्राप्ता इति हेतोः एतस्याः रत्नावल्याः नाम सागरिका अभवत्। सागरिका इति का शब्द्यते। रत्नावली अथवा सागरिका वसुभूतिः रत्नावलीं कथं ज्ञातवान्। विदूषकस्य वसन्तकस्य गलायां रत्नमालां दृष्ट्वा तथा सागरात् सागरिकायाः प्राप्ति विषयं श्रुत्वा वसुभूतिः रत्नावली इति अजानत्। विदूषकस्य वसन्तकस्य गलायां रत्नमालां दृष्ट्वा तथा सागरिकात् सागरिकाया प्राप्ति इति विषयं श्रुत्वा वसुभूतिः रत्नावलीम् इति ज्ञातवान्। सिंहणेश्वरस्य दुहिता का रत्नावली अथवा सागरिका। तात इत्यस्यार्थः कः पिता। अम्ब इत्यस्यार्थः कः मातः। का वसुभूतेः उपरि पतित्वा मोहङ्गता रत्नावली वासवदत्तायाः भगिनी का रत्नावली। का रत्नावलीम् आलिङ्गितवती वासवदत्ता। उदात्तवंशस्य कोऽर्थः उच्चकुलोत्पन्नः सम्भ्रान्तवंशीयः उदारकुलोत्पन्नः। परिच्छेदः शब्दस्यार्थः कः अलङ्कारः अथवा भूषणम्। ज्यायसी शब्दस्यार्थः कः ज्येष्ठा। अद्य एतावत्पर्यन्तं चतुर्दश भागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः पंचदश भागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।